गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वरा गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। मातापितृभ्यो नमः। श्रीमन्नारायण रामानुजतिभ्यो नमः। श्रीमते रामानुजाय नमः। ఓం నమో వెంకటేశాయ. తుమ్కుంట స్వయంభూ సింహం కసి కళ్యాణ వెంకటేశ్వర స్వామి దేవాలయంలో ప్రతిరోజు కూడా వేద పఠంలో భాగంగా ఈరోజు హరి ఓం అగ్నేస్తనోరసి విష్ణవే త్వా సోమస్య తనోరసి విష్ణవే త్వాతిథేరాతిథ్యమసి విష్ణవే త్వాశ్యేనాయ త్వా సోమభృతే విష్ణవే త్వాగ్నయే త్వారాయస్పోషధే విష్ణవే త్వా అగ్నేర్జనిత్రమసి వృషణోస్త ఉర్వశ్యస్య ఆయురసి పురోరవాసి గాయత్రేణ త్వా ఛందసా మంధామి త్రైష్ఠుభేన త్వా ఛందసా మంధామి జాగతేన త్వా ఛందసా మందామి భవతం నః సమనసో సచేదసా వరేపసో మా యజ్ఞహిశిష్టం మా యజ్ఞపతిం జాతవేదసో శివో భవతమర్జనః అగ్నా ఆవగ్నిశ్చరతి ప్రవిష్టః ఋషీణాం పుత్రో అభిషస్తి పావాః సనహస్యో నః సుయజాయజేహ దేవేభ్యో హవ్యః సదమప్రయచ్చన్ స్వాహా ఆపతయే త్వా పరిపతయే గృహ్ణామి తనూనప్త్రే శాక్వరాయ శక్వన ఓజిష్టాయ అనాదృష్టమస్య నా అదృశ్యం దేవానామోజో నభీషస్య భీషస్తిపా అనభీషస్యేన్యమంజసా సత్యముపగేషస్వితే మాదాః అగ్నే వ్రతవా ఆస్త్వే వ్రతవా ఆయా తవ తనూర్యసా మయ్యోః మమ తనూరేషాస్త్వయి సహనౌ వ్రతపతే వ్రతాన్యను మే దీక్షాం దీక్షాపతిర్మన్యతామనోతపస్తపస్పతిః ఆశురసుష్టే దేవసోమాప్యాయతామింద్రాయై కదన విదేః ఆతుభ్యమింద్రప్యాయతామాత్తమింద్రాయాప్యాయస్వః ఆప్యాయస్మాంతృఘింద్రన్యా మే దయా స్వస్తిః ते देव सोमस्तुत्यामशीय एष्टाः रायः प्रेषे भगाय ऋतमुतवादिभ्यो नमो ज्यावा पृथिवीभ्यां याते अग्ने यशया तनोर्वर्तिष्ठा आघवारेष्टा उग्रं वचो आपावदीत्वेषं वचो अपा पदीत् स्वाहा याते अग्ने रजया तनोर्वचिष्टा गह्वरे पुष्टाः उग्रं वदो अपावदीत् स्वाहा याते अग्ने हरिषया तनोर्वर्जिष्टाः गह्वरेष्टा उग्रं वचोः अपावदीत् वेषं वचोः अपावदीत् स्वाहा तत्तायने एमेसि वित्तायने एमेस्यवतात्मानां नादिता आदवतान्या व्यदिता आद्विदेदग्निर्नभो नामाग्ने अंगिर आयनानां नेह्योऽस्यां पृथिव्यामसि तेनादृष्टन्नाम यज्ञयन्ते नत्वा ददे विदेदग्निर्नभो नामाग्ने अंगिर आयुनानां नेह्योः द्वितीयस्यां पृथिव्यामसि यत्तेनादृष्टं नाम यज्ञयन्ते नत्वा ददे विदेदग्निर्नभो नामाग्ने अंगिर आयुनानां नेह्यस्तृतीयस्यां पृथिव्यामसि यत्तेनादृष्टं नाम यज्ञयन्ते नत्वा ददे अनुत्वा देववीतये
सिंहासी सपत्नसाहि देवेभ्यः कल्पस्वसी हियासि सपत्नसाहि देवेभ्यः शुन्दस्वसीयापि सपत्न्यसाहि देवेभ्यः शुम्भस्वः इन्द्रघोषस्त्वा वसुभिः पुरस्तात् पादो प्रचेता अस्त्वा रुद्रै पश्चात् पादोः मनोजवा स्वा पितृभिर्दक्षिणतः पादो विश्वकर्मा त्वादितैरुत्तरतः पातिदमहन्तप्तं वार्महिर्या यज्ञानि सृजामे सिंहासि स्वाहा आसीह्यस्यादित्यवनि स्वाहा सिंहासि ब्रह्मवनि क्षत्रवनि स्वाहा सिंहासि सुप्रजावनि रायस्पोषवनि स्वाहा सिंहस्यावः देवान्यजमानाय स्वाहा भूतेभ्यः स्वाहा ध्रुवोऽसि पृथिवीं द्रुहा ध्रुवक्षिदस्यन्तरीक्षुद्रा यच्युतक्षिदसि दिवन्द्रहग्ने पुरीशमसि यज्ञते मना उत यज्ञते धियो विप्रा विप्रस्य बृहतो विपश्चितः विहोत्र ददे वयुना विदेक इन्मही देवश्च सवितुः परिष्टुतिः स्वाहा इदं विष्णुर्विचक्रमे त्रेधा निददे पदं समूढपस्य वां सुरे स्वाहा इरावती तेनुमतिः भूतः सुयावसीनी मनवे दशस्याव्यस्कब्धारोदसे विष्णवे ते दाधर्द पृथिवीमभीतो मयोकैः स्वाहा देवश्रुतौ देवीश्वा गोशत्रम्बाजीः प्रेतमद्भरं कल्पयन्ति ऊर्ध्वं यज्ञं नयतं माजिह्वरतं संगोष्ठमावदन्ते एवि दूर्ये आयुर्मा निर्वादिष्टं प्रजां माह निर्वादिष्टमतरमेधां वर्षन् पृथिव्याः विष्णोरुकं वीर्यानि प्रवोचं ह्यपार्थिवानि व्योमेरजांसि यो अस्कभायदुत्तरः सदस्तं विचक्रमानस्त्रेदोरुघायो विष्णवे त्वाः दिवो वा विष्ण उत वा पृथिव्या महो वा विष्णाः उरोऽनन्तरिक्षात् उपाहिरस्ता वसुना अपृणस्वा प्रयच्छ दक्षिणा तूताः सव्याद् विष्णवे त्वाः विष्णुस्तवते वीर्येण मृगो नभिहिमकुचरो गिष्टाः यस्यो ऋषित्रिशविक्रमणेषु दक्ष्यन्ति भुवनानि विश्वाः विष्णोरराटमसि विष्णोस्तप्रेष्ठो विष्णोश्विरसि विष्णोर्ध्रुवसि वैष्णवसि विष्णवे त्वाः देवस्य त्वा सवितुर्विष्णुर्बाहुभ्यां पूष्णोस्ताभ्याम् अदधे नार्यसि नमः रक्षसाङ्ग्रीवा अभिक्रन्तामे बृहन्नसि बृहद्रवा बृहन्तिमिन्द्राय वाचम् रक्षोहनां बलगहनं वैष्णवीमिदमहं तं बलगमुत्किरामि यम्ने निष्ठो यममात्योः निचकानेदमहन्तं बलगमुत्किरामि यम्मे समानो यमसानो निचखानेदमहन्तं लगमुत्केरामि यम्ये सबन्धुर्य मसबन्धुर्निखचानेदमहन्तं बलगमुत्किरामि यम्ये सजातो यमसजातो निज खानोत्कृत्ये कानोत्कृत्याङ्गिरामे स्वराडसि सपत्नः सत्रराज्यस्य विमातिः जनराडसि रक्षोः सर्वराज्यमित्रः रक्षोहनो वो वलगहनः प्रोक्ष्यामि वैश्यवान् रक्षोहनो वोः वलगहनो वनयामि वैष्णवान् रक्षोहना वो वलगहनो वृस्तृणामि वैष्णवान् रक्षोहनावां वलगहना उपददामि वैष्णवीं रक्षोहनावां वलगहनो अद्युहामि वैष्णवीं वैष्णवसि वैष्णवास्तः देवस्य ता सवितुर्विष्णुर्बाहुभ्यां पूष्णो हस्ताभ्याम् अददे नार्यसि नमः रक्षसां ग्रीवा अभिकृन्तामि यवोऽसि यवयास्मद्वेषोः यवयारातिर्देवत्वान्तरिक्षाय त्वा पृथिव्यै त्वा शुन्धन्तां लोकाः पितृशदनमसि उद्धीवस्तभा आन्तरिक्षं पुनद्रुहस्व पृथिव्यां द्युतान् स्वाहा मारुतो मिनोतो मित्रावरुणाः ध्रुवेण धर्मणाः ब्रह्मवनित्वा क्षत्रवने रायस्पोषवने अद्युहामे ब्रह्मद्रुहं क्षत्रं द्रुहायुर्भोः प्रजान् द्रुहो ध्रुवासीन्द्रुवोऽयं यजमानस्मिन्नायतने प्रजया पशुभिर्भूयात् घृतेन द्यावा पृथिवी पूर्वे ज्यामिन्द्रस्य चिरसि विश्वजनस्य चायाः
परित्वा गिर्वनो गिरि इमा भवन्तु विश्वतः वृद्धा आयुमनुवृद्धया जुष्टा भवन्तु जुष्टयः इन्द्रस्य सूर्यसि इन्द्रस्य ध्रुवोऽसि ऐन्द्रमसि वैश्वदेवमसि विभोरसि प्रवाहनो हन्निरसि हव्यवाहनश्वातोऽसि प्रचेतस्तुतोऽसि विश्ववेदाः उशिगसि कविरञ्जारिरसि बम्भारीरवस्योरसि इदुस्वाच्यन्यूरसि मार्जालीयः सम्राडसि कृशानोपरिषज्योऽसि पवमानो नभोऽसि पृथक्वामृष्टोऽसि हव्यसूदनः उतदामास्विश्वर्ज्योति समुद्रोऽसि विश्वव्यचा अङ्गोऽस्येकपादहिरसि भुज्यो वागस्येन्द्रमसि सदोऽस्यत्यसद्वारोः मामा सन्ताप्तमद्मना मद्दपते प्रमातिरस्वस्ति मे अस्मिन् पतिदेवयाने भूयात् मित्रस्य मा चक्षुपेक्षध्वमग्मयः सगरास्तसगरेण नाम्ना रौद्रेणानीकेन पातमाग्नयः पिप्रुतमाग्नयो गोपायतमा नमो वोऽस्तु मामायिशिष्टः ज्योतिरसि विश्वरूपं विश्वेशां देवानासमित् सोमा तनुकृभ्योद्वेषोऽभ्योऽन्यकृतेभ्यः कुर्यन्तासि वरोधः स्वाहा जुषानो अप्तुराज्यस्य वेतु स्वाहा अग्नेन यसुपधाराये अस्मान् विश्वानि देववयुनानि विद्वान् योज्यस्मज्जुहुरानमेनो भूयिष्ठान्ते नम उक्तिं विधेम अयं नो अग्निर्विरिवस्कृणोत्वयं मृदः पुर एतु प्रभिन्दन् अयं वाजाञ्जयतु वाजसातावयः शत्रूञ्जयतु ऊर्जदृशाना स्वाहा गुरुविष्णो विक्रमस्वो रुक्षया नस्कृति घृतं घृतये योने पिब प्रयज्ञपतिं स्वाहा देवः सवितरेषु ते सोमस्तरक्षस्व मात्वाधवन् एतत्त्वं देवसोमदेवो देवा उपागा इदमहं मनुष्यान्त्रः राजस्पोषेण स्वाहा निर्वरुणस्य पाशान्मुच्येः अग्ने व्रतपास्ते व्रतपाया तव तनुर्मय्य भूदेशा स्वासात्वयि यो मम तनुस्त्वय स्तनोस्त्वय्य भूदिया सामये यदा यदं नो व्रतपते व्रतान्यनुमे दीक्षां दीक्षापतिरमस्तानु तपस्तपस्पतेः गुरुविष्णो विक्रमस्वो रुक्षया नस्कृति घृतं हृतयो नोऽपि प्रयज्ञपतिं तिरस्वाहा आतन्यागाम्नान्युपागमर्वाक्त्वाः परेभ्यो विदम्बरो वरेभ्यः तं त्वा जुषामहे देववनस्पते देवयुज्याय देवास्त्वा देवयज्याय जुषन्तां विष्णवे त्वा ओषधेत्राय स्वस्वदिते मैनहिषीः जाम्मा लेकीरन्तरिक्षं माहेस्येः पृथिव्याः सम्भवः अयहित्वा स्वदितिस्तेति जानः परिणाय महते सोभगाय आतस्त्वं देववनस्पते शतवल्श्यो विरोह सहस्रवल्श्या विवयः रुहेमा ॐ शान्ति शान्ति शान्तिः।